श्रीसिद्धकुञ्जिका स्तोत्रम् शिव उवाच शृणुते विप्रवक्ष्यामि कुञ्जिका स्तोत्रमुत्तमम् येन मन्त्रप्रभावेण चण्डी जापः शुभो भवेत्। न कवचम् नार्गला स्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नापि ध्यानम् च न न्यासो न च वाचनम्। कुञ्जिका पाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम्। गोपनीयम् प्रयत्नेन स्वयोनिः पार्वती मारणम् मोहनम् वश्यम् स्तम्भनोच्चाटनादिकम्। पाठमात्रेण संसिद्धेत् कुञ्जिका स्तोत्रमुत्तमम्। अथ मन्त्रः ॐ ऐं ह्रीं क्लीं चामुण्डायै चेत् ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै